कृष्ण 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 धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापान समायुक्तः पचाम्यन्नं चतुर्विधम् మళ్ళీ ఒకసారి చెప్పండి. అహం వైశ్వానరో భూత్వా పెద్దగా అయిపోయిందా? అహం వైశ్వానరో భూత్వా నాకే వస్తుంటుంది, భూ అనాలి. భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన समायुक्तः पचाम्यन्नं चतुर्विधम् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं
जगद्गुरुम् कृष्णाष्टकमिदं पुण्यम् प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् कृष्णाष्टकमिदं पुण्यम् प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् कृष्णाष्टकमिदं पुण्यम् प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् कृष्णाष्टकमिदं पुण्यम् प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। वसुदेवसुतं देवं